अखिलाण्डेश्वरी पुष्पमालास्तोत्रम्। अध्वातीतपदे अलङ्कृतशिवे अर्थान्तरर्थे परे अत्यर्थे अमलाशये अतिदये अर्धेन्दुभूषोज्ज्वले अध्यक्षे अमराङ्गना परिवृते अध्यात्मविद्यामये अव्यक्ते अचलाधिराजतनये वन्देऽखिलाण्डेश्वरी। आद्ये आगमसम्प्रदायनिपुणे आचार्यवर्यार्चिते आधारादिसरोजपीठनिलये आलोलनीलालके आताम्राधरचारुमन्दहसिते आपीनवक्षोरुहे आब्रह्माच्युतशङ्करार्चितपदे वन्देऽखिलाण्डेश्वरी। इच्छाज्ञानसमस्तशक्तिसहिते इन्दीवरश्यामले इन्द्रोपेन्द्रवरप्रदे इभवनाधीशेयिनाराधिते इज्ये इन्दुनिभानने इभनुते इष्टार्थसिद्धिप्रदे इन्द्राणी नमिते इभाननसुते वन्देऽखिलाण्डेश्वरी। ईशे ईशविरञ्चि शौरिवरदे ईड्यालि ईशात्मिके ईर्ष्यादूषितचित्तदूरचरणे ईशप्रिये ईश्वरी ईड्ये ईश्वरवामभागनिलये ईङ्कारक्लुप्तोदये ईशेत्वादिमहाविभूतिनिलये वन्देऽखिलाण्डेश्वरी। उद्यद्भानुसहस्रकोटिकिरणे ऊर्वीधरेन्द्रात्मजे उत्फुल्लाम्भुजलोचने उभयकावेर्यन्तरालाश्रये उद्यच्चन्द्रनिभानने उरुतरे उच्चासने उज्ज्वले उद्दामद्युतिपुञ्जमञ्जुलतरे वन्देऽखिलाण्डेश्वरी। ऊहापोहविवेकबाह्यनिलये ऊनातिरिक्तोज्ज्वले ऊर्जस्वन्मणिमेखलाविलसिते ऊरीकृतार्थप्रिये ऊर्ध्वाधोद्भवयोगमूलनिलये ऊष्मापहारोज्ज्वले ऊतः क्षीरसुधाधृतत्रिभुवने वन्देऽखिलाण्डेश्वरी। ऋग्वेदादिनिषेविते ऋतुनते ऋद्धानुकम्पावहे ऋद्धामोदमुखेप्सिते ऋतुनते ऋक्षौघसंसेविते ऋक्षाधीशकलान्विते ऋणतमो भास्वत्पदाम्भोरुहे हृद्यापूरितविष्टपत्रयनुते वन्देऽखिलाण्डेश्वरी। रूपारूपसदाशिवान्तरगते रूपे सदा रूपिणी रूपातीतपरापरार्थनिलये रूढप्ररूढात्मिके नृणां जन्मजरापहारनिलये नृत्राणकल्पद्रुमे नृणां पापविमोचनाद्यफलदे वन्देऽखिलाण्डेश्वरी। क्लुप्ताशेषजगन्महेशनिलये क्लुप्ताङ्गरागोज्ज्वले क्लुप्ताक्लुप्तविशङ्ख्यमानविलसन्मध्यावलीरञ्जिते लिङ्गाराधनतत्परे लिकुचराजत्पाणिपङ्केरुहे क्लुप्ताकल्पमनोहराङ्गलतिके वन्देऽखिलाण्डेश्वरी। लूताधीशगजेन्द्रपूजितपदे लूनाहितेशान्विते क्लीङ्काराङ्कितबिन्दुपीठनिलये क्लीङ्काररूपेडिते। लूतातन्तुजडीकृतेशनिलये लूनाहि वल्लीदले। लूताक्ष्मापतिमुक्तिदातृमहिले वन्देऽखिलाण्डेश्वरी। एके एकमहाम्भुराशिनिलये एकान्तक्लृप्तोदये। एकानेकतया विभक्तभुवने एकातपत्रोज्ज्वले। येनी चारुविलोललोचनयुगे एकावलीभूषणे। एतत्तत्त्वमयानिमादिवरदे वन्देऽखिलाण्डेश्वरी। ऐङ्कारासनमध्यपीठनिलये ऐन्द्रादिलोकप्रदे। ऐरावत्युपमानदेहलतिके ऐन्द्रादिशक्तीडिते। ऐङ्काराक्षरवेदवेद्यविभवे ऐश्वर्यदानीक्षणे। ऐमैमित्यनुसन्धानभुवने वन्देऽखिलाण्डेश्वरी। ओमित्येकपदावलीडितपदे ओजो विशेषान्विते। ओष्ठाधावितबिम्बविद्रुमलते ओघत्रयाराधिते। ओघैरप्सरसां सदा परिवृते ओताखिलार्थाधिपे। ओजोराजितवाग्विभूतिविनुते वन्देऽखिलाण्डेश्वरी। औषीरादिसुगन्धिशोभनकचे औत्पत्तिजालप्रिये। औदासीन्यविभिन्नदैत्यविभवे औपाधिकोपान्विते। औधार्याकरपादपङ्कजयुगे औपम्यहीनानने। औमाकान्तपदप्रदार्थिहपदे वन्देऽखिलाण्डेश्वरी। अम्भोजासनमुख्यसेवितपदे अम्भोधरश्यामले। अङ्गाकल्पितरत्नभूषणशते अण्डौघसंसेविते। अम्वाकाशतया विभक्तभुवने अम्भोरुहाङ्घ्रिद्वये। अह्नायान्तकसूदनप्रियतमे वन्देऽखिलाण्डेश्वरी। अस्ताघेऽवनम्रदेवनिवहे अस्तोकभाग्योदये। हर्धाधिक्यमनोहरे अचलजे अष्टाक्षरैरर्चिते। अर्घातीतमनोज्ञभूषणशते अक्षीणसौभाग्यदे। अर्काम्भोरुहवैरिवह्निनयने वन्देऽखिलाण्डेश्वरी। कावेरी पुलिनालये कमलजे कामारि वामालये। कारुण्यामृतलोचने कविनुते कन्दर्पकान्तिप्रदे। कल्याणी क्षितिलोककल्पलतिके कारुण्यवारान्निधे। कालाम्भोधरकम्रकुण्डलधरे वन्देऽखिलाण्डेश्वरी। खर्वाटे खगकेतनानुजवरे खट्वाङ्गपाणिस्तुते। खर्वाखर्वविवर्जिते खगमयूखाराधिते खट्किनी। खद्योतेशवरप्रदे खगनुते खद्योतकोटिप्रभे। खण्डेन्दूज्ज्वलशेखरे खगचरे वन्देऽखिलाण्डेश्वरी। गङ्गावर्तसमाननाभिकुहरे गण्डोज्ज्वलत्कुण्डले। गन्धर्वासुरसिद्धिकिन्नरनुते गन्धोत्तमालेपिते। गम्भीरामृतसिन्धुमध्यनिलये गम्भीर्यधैर्याधिके। गङ्गोत्तुङ्गतरङ्गशेखरयुते वन्देऽखिलाण्डेश्वरी। गीतानन्दमये गिरीशनमिते गीतप्रियाराधिते। गीतोल्लासिनि गीयमानचरिते गीर्नाथसंसेविते। गीष्पद्मावरदे गिरीन्द्रनिलये गीर्वाणवृन्दाञ्चिते। गीते गीतमनोहरे गिरिसुते वन्देऽखिलाण्डेश्वरी। गुप्ते गुप्ततरे गुहेश वरदे गुच्छोज्ज्वलन्मल्लिके। गुह्याचारगते गुरुस्तनभरे गुच्छार्धहारोज्ज्वले। गुल्फस्ते गुणमन्दिरे गुरुवरे गुल्फोल्लसन्नूपुरे। गूढार्थान्तगते गुरुत्तमनुते वन्देऽखिलाण्डेश्वरी। घण्टाघोरनिनादघातितमहादैत्ये घनश्यामले। घर्माघर्ममयूखवह्निनयने घर्मप्रशान्तिप्रदे। घोराघोरविघोषदानवगणप्रोधुष्टघोरारवे। घोराघौघनिवारणे घणनिभे वन्देऽखिलाण्डेश्वरी। चातुर्वर्ग्यफलप्रदे सुचरिते चामुण्डिरूपोत्तरे। चक्राधिष्ठितपादपद्मचतुरे चन्द्रानने चण्डिके। चन्द्रोपेन्द्रचराचरात्मकजगद्रूपे चलत्कुण्डले। चञ्चल्लोचनवञ्चितेश्वरशिवे वन्देऽखिलाण्डेश्वरी। छिद्रग्नस्मितचन्द्रिकाधवलिते छायेश्वराद्योतिते। छन्दान्दोलितभूषणाङ्कितगले छन्दश्रियालङ्कृते। छायाधीशधनञ्जयेन्दुनयने छन्नाधकारारुणी। छन्दोवृन्दमहासुकान्तिनिलये वन्देऽखिलाण्डेश्वरी। जम्बूमूलनिधे जनार्दननुते जम्भारिसम्भाविते। जम्बूद्वीपमनोज्ञकल्पलतिके जह्नावात्मजाशेखरे। जन्मव्याधिजरापहे जलमये जाम्बूनदालङ्कृते। जाम्बूनाथमनोहरे जननुते वन्देऽखिलाण्डेश्वरी। झञ्झावाततरङ्गितप्रविमलश्रीनिर्झराप्लाविते। झङ्कारीकृतषट्पदालकभरे जाटीत्यबुद्धिप्रदे। झर्झारारवभूषणे झलझलन्मञ्जीरपादाम्बुजे। झल्लीमद्धलझर्झरस्वननुते वन्देऽखिलाण्डेश्वरी। ज्ञानानन्दमहासमुद्रतरणी ज्ञानात्मरूपापरे। ज्ञानज्ञेयमये त्वदङ्घ्रिभजतां ज्ञानप्रदे ज्ञानिनाम्। ज्ञानाज्ञानमयस्वरूपिणि शिवज्ञानप्रकाशप्रदे। ज्ञातिक्षेत्रकलत्रधान्यधनदे वन्देऽखिलाण्डेश्वरी। तक्काद्यायुधभूषणोज्ज्वलकरे ठावीक्ष्यमानानने। ढिम्भाहुङ्कृतढङ्कृतासुरशरे डोलाडिडेशस्मिते। डिम्भाकारतया सुपालितजने ढक्कारवोद्धोषिते। ढण्ढण्ढेति झटिक्वणादिमहिते वन्देऽखिलाण्डेश्वरी। तत्त्वार्था प्रतिपाद्यमानचरणी तत्त्वत्रयोदीपिके। तत्त्वातीतपदे तपोधननुते तारेशचूडामणि। तारुण्यामृतसिन्धुमध्यलतिके तार्क्ष्यध्वजाराधिते तापेच्छस्तबकद्युते तनुलते वन्दे किलाण्डेश्वरी। स्थानुप्रेमनिधे स्थितेशमहिते स्थैर्यस्थिते स्थापिके स्थानास्थानकृतार्थदेहि निवहस्थित्यन्तसर्गोद्यते। स्थानाधिक्यमनोहरे स्थिरतरस्थान्वन्तरालाश्रये स्थूलागोचरदर्शने स्थितिमये वन्दे किलाण्डेश्वरी। दाक्षाचारवरप्रदे दमयुते दक्षे दयाङ्कूरिते दान्ते द्रष्टुमनोहरद्विजवरे दन्तावलाराधिते। दानादानविदानचोदनपरे दातृस्वरूपापरे दैन्याध्यात्मिकतापहारिचरणे वन्दे किलाण्डेश्वरी। दिव्यज्ञानमये दिवाकरनिभे दिव्यम्बरालङ्कृते दिव्यस्त्रीजनसेविते द्विजमये दीक्षाप्रदानोद्यते। दीप्ते दीप्तशशाङ्कवह्निनयने दीनादिमुक्तिप्रदे दिक्पालादिदिगम्बरार्चितपदे वन्दे किलाण्डेश्वरी। दुर्भिक्षादिसमस्तदुःखहरणे दुःशीलतापापहे दुर्गाद्यावृतिदेवतार्चितपदे दूर्वाङ्कुरश्यामले। दुर्लक्ष्यागमचित्तदूरचरिते दुर्गादिवस्यापरे दुर्वासादिमुनीश्वरस्तुतिपदे वन्दे किलाण्डेश्वरी। धर्मिष्ठे धरणीधरेन्द्रतनये धाराधरोद्यत्प्रभे धम्मिल्लाञ्छितमल्लिकादिकुसुमे धर्मादिसंसेविते। धर्माध्यर्थचतुष्ट्यस्थितिपदे धामत्रयाराधिते धन्ये धार्मिकचित्तनित्यनिलये वन्दे किलाण्डेश्वरी। नानारत्नविभूषणे नवघनश्यामे नटेशप्रिये नक्षत्रेशधरे नगेन्द्रनिलये नागारिवाहानुजे। नानादेववृते नरोत्तमनुते नाथे नृमुक्तिप्रदे नाकौको गणनम्यमानचरणे वन्दे किलाण्डेश्वरी। नीहाराचलकन्यके निगमये नित्यात्मिके निर्मले निःशेषाण्डसुमातृके निशिचराराध्ये निशीशाङ्किते। नीपारण्यनिवासनित्यरसिके निर्निद्रपद्मेक्षणे निःशोकाकृतिके निरञ्जनपदे वन्दे किलाण्डेश्वरी। पद्मे पद्मनिभानने परतरे पद्मार्चिताङ्घ्रिद्वये पद्मस्ते परदानवारिविनुते पद्मासनाराधिते। पद्मासये परलोकसाधनपरे पञ्चाक्षरालङ्कृते पक्षापक्षविवर्जिते परशिवे वन्दे किलाण्डेश्वरी। फुल्लाम्भोजदलेक्षणेन्दुविकृतालीकाभिरामानने भूत्काराहि फणाधरेन्द्ररमणी नृत्तान्तरालस्थिते। स्फायत्पण्डितसूक्तिमर्मविभवे स्फाटिक्यतेजोमय स्फूर्जत्कान्तिमये फणीन्द्रवरदे वन्दे किलाण्डेश्वरी। बाले बालपराक्रमे बहुविधे बालप्रवालाधरे बालादित्यसमप्रभे। प्रभे बहुनुते बालेन्दुभूषोज्ज्वले। बन्धुकारुणविग्रहे बहुविधब्रह्माण्डभाण्डोदरी। ब्रह्मागस्त्यसुरेन्द्रवन्दितपदे वन्देऽखिलाण्डेश्वरी। भावातीतपदप्रवर्तितगुणे भाषे भवराधिते। भावाद्ये भवरोगभञ्जनकरे भद्रे भयच्छेदिनी। भव्ये भाग्यवदुत्तमीड्यचरणे भागीरथीशान्विते। भास्वच्छन्द्रविलोचनार्चितपदे वन्देऽखिलाण्डेश्वरी। माये मन्मथसेविते मरकतश्यामे मनोज्ञामले। मायामोहविवर्जिते मणिमया कल्पे महामञ्जुळे। मायातीतमहामुनीन्द्रवरदे माणिक्यकेयूरके। मालालङ्करणे मतङ्गतनये वन्देऽखिलाण्डेश्वरी। मित्राग्नीन्दुविलोचने महिरभे मीनोल्लसल्लोचने। मिथ्याज्ञानमनोतिदूरचरणे मीनध्वजाराधिते। मीमांसादिसमस्तशास्त्रमहिते मृष्टान्नदानोद्यमे। मित्रोद्भासिनि मित्रवह्निविनुते वन्देऽखिलाण्डेश्वरी। मुग्धे मुग्धशशाङ्कशेखरयुते मूलागमार्थोदये। मुक्ते मूषिकवाहनार्चितपदे मूर्तित्रयाराधिते। मालाधारगते मुखाब्जविलसन्मुक्तस्मिते मुक्तिदे। मुद्रामोदितमानसे मुनिनुते वन्देऽखिलाण्डेश्वरी। यज्ञे यज्ञफलप्रदे यमनुते यक्षेश्वराराधिते। यक्ष्मघ्ने यमसूदनप्रियतमे यज्ञेश सम्पूजिते। यन्त्रस्थे यतिपूजिते यतिकृतश्रीचक्रभूषोज्ज्वले। यक्षिण्यादिसमस्तशक्तिविनुते वन्देऽखिलाण्डेश्वरी। रामे रामवरप्रदे रसकले राजीवपत्रार्चिते। राकाचन्द्रनिभेरमार्चितपदे राजाधिराजानते। रम्ये राजतशैलशृङ्गनिलये रत्याप्तपत्यानुते। रागद्वेषविहीनचित्तसुलभे वन्देऽखिलाण्डेश्वरी। लावण्याम्बुनिधे ललाटनयने लम्बोदराराधिते। लाक्षारञ्जितपादपद्मयुगले लम्बालकोद्भासिते। लङ्केशारिनुते लयोद्भवकरे लक्ष्मीपतीर्यप्रिये। लक्ष्यालक्ष्यमनोज्ञमध्यलतिके वन्देऽखिलाण्डेश्वरी। वामे वारिजलोचनार्चितपदे वाग्देवताराधिते। वामाद्ये वरशैलराजतनये वामादिशक्त्यात्मिके। वश्याकर्षणसिद्धिमूलगुलिके वादित्रनादप्रिये। वाणीवल्लभवज्रपाणिवरदे वन्देऽखिलाण्डेश्वरी। शान्ते शङ्करवल्लभे शशियुते शातोदरी श्यामले। शङ्काहीनविशोकदे शतमखाराध्ये शशाङ्कानने। शक्ते शक्तिधरार्चिते शमधनाधीशार्चिते शारदे। शैवाद्यागमपारगे शमधने वन्देऽखिलाण्डेश्वरी। षट्चक्रधरार्चिते चक्रान्तगते षडक्षरमये षट्त्रिंशत्तत्त्वात्मिके षट्पद्मान्तपुरे षडाननुते षट्कोणसम्भाविते षट्वक्त्रद्विपवक्त्ररामवरदे षट्ग्रन्थिवन्द्यात्मिके षट्शक्तिप्रभवात्मनः प्रियतमे वन्देऽखिलाण्डेश्वरी। सर्वाभीष्टफलप्रदे सुमतिभिः संसेविते सात्विकै सर्वालङ्करणे सदाशिवमये सम्पत्करे साक्षिणी सादिस्ये सरसीरुहाक्षियुगले सङ्घट्टवक्षोरुहे साक्षात्कारिणि सर्वलोकवरदे वन्देऽखिलाण्डेश्वरी। हाहाकाररवैस्त्रिभिस्तुतपदे हाराभिरामे समे हंसोल्लासितरम्यविश्वविभवे हम्बीजमूलाङ्कुरे हस्ते हस्तिवनालये हरिहर ब्रह्मेन्द्रवन्द्येश्वरी हंसातीतपदे हकारचरिते वन्द्येऽखिलाण्डेश्वरी। लम्बीजे लकुले लता मृदुतनो लङ्कारसम्पूजिते लम्बीजेन सुलक्षिते विभवे क्लीङ्काररूपान्विते लान्ते हन्तगरे जवात्समुदिते त्रस्तान् सुरान् वीक्ष्य तत् लान्ते के विनियच्छदीशमहिले वन्देऽखिलाण्डेश्वरी। क्षोणीशाग्र्यपदैकलक्षणविधिक्षेपप्रमाणे क्षणे क्षिप्रादक्षिणकुक्षिशिक्षणमनः क्षेत्रज्ञसंरक्षिणी त्र्यक्षालक्ष्यतिथिक्षुदक्षुदमनक्षान्तान्तसंवीक्षणे क्षन्तव्यं क्षितिभृत्सु ते स्तुतिवचः क्षुद्रं मदीयं शिवे। इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ती सूक्तिसौरभ्यसारैः शिवपदमकरन्दस्यन्दिनी मन्निदाना मदयतु कविभृङ्गान् मातृका पुष्पमालाम्। इति अखिलाण्डेश्वरी पुष्पमालास्तोत्रं सम्पूर्णम्।